नमो भगवते वासुदेवाय। रामायण पारायण समापन क्रमः। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीमहीषाः। को ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्य पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अदना सदना सन्तु जीवन्तु शरदां शतं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः। यन्मङ्गलं सहस्राक्षे सर्वदेव नमस्कृते रुद्रनाशे समभवत् तत्ते भवतु मङ्गलम्। मङ्गलं कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम्। यन्मङ्गलं सुपर्णस्य विनदा कल्पयत्पुरा अमृतं प्रार्थयानस्य तत्ते भवतु मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नदो वज्रधरस्य यत् अतिथिर्मङ्गलं प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमदो विष्णोरमिद तेजसः यथासीन्मङ्गलं राम तत्ते भवतु मङ्गलम्। ऋतवस्सागरद्वीपा वेदालोकादिशच्यते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावान् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। जय बोलो रामायण भगवान की जय। सीता लक्ष्मण भरत शत्रुघ्न हनुमन समेत श्री रामचंद्र मूर्ति की जय। जानकी कांत स्मरणं जय जय राम राम।